ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं स्तोत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। गतवर्गे वयं वैयाकरणविषये तथा व्याकरणविषये व्याकरणपरम्परा विषये परिचयं प्राप्तवन्तः। अनन्तरं द्वितीयपाठे वर्णानां विषये इदानीं द्वितीयपाठे चर्चां कुर्मः। वर्णाः इत्युक्ते वर्ण्यते प्रेर्यते इति वर्णाः। वर्णानां समूहः एव पदं, पदानां समूहमेव वाक्यम्। वर्णज्ञानम् आवश्यकं। किमर्थं? पद उच्चारणार्थं, वर्ण उच्चारणार्थं तथा पद उच्चारणार्थं पदज्ञानम् आवश्यकं। किमर्थं? वाक्यनिर्माणार्थम्। अतः वर्णादारभ्य वाक्यपर्यन्तं चर्चां कुर्मः। कथं वर्णानाम् उच्चारणं भवति, वर्णानां भेदः कः इति अस्मिन् पाठे वयं पठामः। पूर्वकक्षायाम् अस्माभिः पठितं वर्णाः त्रिविधाः भवन्ति। स्वराः 12 भवति, व्यञ्जनानि 30 भवति, अयोगभागः 4 अस्ति। संहत्य 69 वर्णाः सन्ति। अनन्तरं स्वराः, ये स्वराः स्वयं राजन्ते इति स्वराः, स्वतन्त्रया उच्चार्यमाणाः स्वराः इति। स्वराणां भेदः कः? ह्रस्व दीर्घ बत इति
स्वराणां त्रिविधः भेदः अस्ति। ह्रस्वः इत्युक्ते एकमात्राकालेन उच्चार्यमाणाः स्वराः ह्रस्वाः। द्विमात्राकालेन उच्चार्यमाणाः स्वराः दीर्घाः। प्लुतस्वराः इत्युक्ते त्रिमात्राकालेन अथवा अधिकमात्रेण कालेन अधिकमात्रिककालेन उच्चार्यमाणाः स्वराः प्लुतस्वर्णाः भवन्ति। तस्य प्लुतस्वरस्य चिह्नम् एतावत् भवति। अकारः अनन्तरं त्रि अस्ति। त्रि इत्युक्ते त्रिमात्रा कालः अस्ति। त्रिमात्रकालेन अथवा अधिकमपि भवितुं शक्यते। एते एव भवति पुतः। व्यवहारे अपि अस्ति। यदि कोऽपि आह्वयति हे राम, तत्रापि प्लुतः भवति। इदानीम् उदात्तः अनुदात्तः स्वरितः विषये चर्चां कुर्मः। उदात्तः वयं जानीमः। उदात्तः इत्युक्ते किम्? अक्षराणाम् अधः, अक्षराणां वेदविषये अक्षराणाम् अधः यदि रेखा अधः अथवा उपरि रेखा नास्ति चेत् तदेव उदात्तः इत्युक्ते उदात्तः तु ऊर्ध्वभागेभ्यः उच्चार्यमाणाः स्वराः उदात्ताः भवन्ति। तस्य कथं स्वराः उदात्तः इति ज्ञातुं शक्यते? तस्य चिह्नं कोऽपि चिह्नं न भवति। उपरि वा अधः कोऽपि चिह्नं न भवति, तदेव उदात्तः। तदेव अत्र अस्य पुस्तकस्य रचयिता दत्तं, वयं पठामः। उदात्तः अनुदात्तः स्वरितः उच्चैः उदात्तः इति सूत्रमस्ति। अनुदात्तः नीचैः उदात्तः, स्वरितः इत्युक्ते समाहारः स्वरितः। तदेव फुट्नोट् अस्ति। उच्चैः उदात्तः प्रथम अध्याये द्वितीय पादे 39 सूत्रम्। उच्चैः उदात्तः नीचैः अनुदात्तः समाहारः स्वरितः इति। नीचैः उदात्तः इत्युक्ते अधोभागेभ्यः, घण्टादिस्थानेभ्यः अधोभागेभ्यः उच्चार्यमाणाः स्वराः उदात्तः। समाहारः स्वरितः इत्युक्ते उभयोः स्थानेभ्यः समाहर्यते इति समाहारस्वरिताः। सर्वे स्वराः पुनः इत्युक्ते पूर्वम् अस्माभिः दृष्टमेव त्रिविधाः भवन्ति, ह्रस्वः, दीर्घः, प्लुतः इति। अनन्तरं पुनः त्रिविधाः भवन्ति स्वराः, उदात्ताः, अनुदात्ताः, स्वरिताः इति। एते वेदे एव प्रसिद्धाः। वयं जानीमः वेदे एव सहना भवतु इति शान्तिपाठे अपि अस्ति। सहना भवतु, स अस्मिन् वर्णे अकारः अस्ति किल, तस्य अनुदात्तस्वरः। ह तत्रापि अकारः अस्ति, तस्य उदात्तः स्वरः। न तत्र आकारः अस्ति, दीर्घ आकारः, तस्य स्वरः स्वरितः। सहना भवतु इति वेदे एव प्रसिद्धाः भवन्ति स्वराः उदात्तः अनुदात्तः स्वरितः इति विभक्ताः स्वराः वेदे एव प्रसिद्धाः भवन्ति। वेदपुस्तकेषु एतान् चिह्नद्वयेन दर्शयन्ति। चिह्नद्वयं यदि कोऽपि चिह्नं नास्ति चेत् उदात्तः, चिह्नम् अस्ति चेदेव अनुदात्तः स्वरितः इति ज्ञातव्यं। कथं? तदेव अत्र दत्तं, पश्यामः। यदि किमपि चिह्नं नास्ति तर्हि तत्र उदात्तस्वरः भवति। किमपि चिह्नम् इत्युक्ते रेखा अधः वा उपरि वा यदि कोऽपि
चिह्नं नास्ति चेत् उदात्तस्वरः भवति। तद्यथा अ इ उ। यदि अक्षराणाम् अधः रेखा अस्ति चेत् तर्हि अनुदात्तस्वरः भवति। तद्यथा अ इ उ भवति। अनुदात्तस्वरः तेषाम् उच्चारणं कस्मात् केभ्यः स्थानेभ्यः भवन्ति? अधस्तात् अधोभागेन भवति। अधोभागेन अधो उच्चारणस्थानानाम् अधोभागेभ्यः भवन्ति उच्चारणं तेषां। यदि अक्षराणाम् उपरि रेखा अस्ति तर्हि स्वरितस्वरः। तद्यथा अ अ इ उ उपरि अस्ति किल रेखा, स्वरितः भवति। वैदिकम् उदाहरणं यथा शन्नो मित्रशं वरुणः। अत्र नो तत्र ओकारः अस्ति। केवलम् एतानि चिह्नानि तु स्वराणामेव भवति। व्यञ्जनानाम् उच्चारणं स्वयं न भवति। स्वयं भवति वा? न भवति। स्वरेण सहेन एव व्यञ्जनानाम् उच्चारणं भवितुं शक्यते। अतः ओकारस्य स्वरितस्वरः। नि अत्र इकारस्य अनुदात्तस्वरः। शम् अत्र अम् अस्ति, अ अस्ति, तत्र स्वरः किम्? उदात्तः इति। एतावत् ज्ञातव्यं वेदविषये। अस्मिन् मन्त्रे शम् अत्र शकारः अकारः मकारः। अकारः अस्ति किल, तत्र इत्यत्र विद्यमानः अकारः, अकारस्य स्वरः कः? उदात्तः। उदात्तः इत्युक्ते ऊर्ध्वभागेन उच्चार्यमाणः उदात्तः भवति। नो अत्र नकार प्लस ओकार अस्ति। ओकारस्य स्वरः स्वरितः भवति। इत्यत्र विद्यमानः ओकारः स्वरितः। नि मकार प्लस इकार इत्यत्र विद्यमानः इकारः अनुदातः भवति। त्र इति संयुक्तव्यञ्जनम् अनन्तरं स्वरः अपि अस्ति। तकारः रेफा प्लस अकारः। अकारस्य उच्चारण अकारस्य कः स्वरः उदात्तः वा अनुदात्तः वा स्वरितः वा? त्र उदात्तः भवति। उदात्तः इत्युक्ते किम्? उच्चैः उदात्तः। उच्चैः इत्युक्ते ऊर्ध्वभागेभ्यः, केवलम् ऊर्ध्वभागेभ्यः उच्चार्यमाणः इति ज्ञातव्यं। न उपरि रेखा अस्ति इति न ज्ञातव्यम्। You understand what I'm saying? Yes, sir. Yes, There is a common mistake what people do. You know what it is? They think because of the Panini Sutra, Uchchehi Udataha, they think Uchchehi Udataha means on above the swara there will be a sign. They think not that. That is why Uchchehi Udataha. Uchcha is Urdhva Bhagebhyaha ityartaha. The Panini Sutram Uchchehi Udataha. That Uchcha is not loudly. Understand? Not loudly. Urdhva Bhagebhyaha. That sound, the sound is only for the vowels, which comes from the upper part of the vocal organ. Because a sign is there above the vowel, don't think it is Uchchai. That is a common mistake we do. Samahara Swaritaha. Tasya eva chinnam bhavati, upari reka bhavati. Udatah kimapi chinnam na bhavati. Idanim. स्वरः रस्वः दीर्घः कृतः इति त्रिविधाः भवन्ति। अनन्तरम् अन्यविभाजनमपि अस्ति। उदात्ताः अनुदात्ताः स्वरिताः। अनन्तरं पश्यतु अनुनासिकः अननुनासिकः अपि भवति। एकं डाक्युमेण्ट् दर्शयामि, पश्यतु। पूर्वं दृष्टमेव।
तत्र पश्यतु वर्णाः वर्णानां भेदः लिखितम् अत्र नासिकाकृतभेदः इत्युक्ते स्वराणां नासिकः इत्युक्ते मुखसहितनासिकया उच्चार्यमाणाः स्वराः मुखसहितनासिकया अनुनासिकाः भवन्ति। नासिकां विना उच्चार्यमाणाः स्वराः अननुनासिकाः भवन्ति। अतः नासिककृतभेदः अनुनासिकः अनुनासिकः इति द्विधा भवति। कालकृतभेदः ह्रस्वः दीर्घः पुतः इति वयं जानीमः। स्थानकृतभेदः स्थानभागकृत भाग इत्युक्ते पोर्षन् पार्ट। स्थानभागकृतभेदः उदात्तः अनुदात्तः स्वरितः इति। अतः प्रत्येकवर्णस्य कति सवर्णाः सन्ति? अनुनासिका अनुनासिका इति द्वौ अस्ति। अनन्तरं कालकृतभेदः अस्ति 3। अनन्तरं स्थानकृतभेदः 3। अतः यदि अकारस्य कति भेदाः सन्ति? 18 भेदाः सन्ति। अकारस्य 18 सवर्णाः सन्ति। तद्वदेव इकारस्य, तद्वदेव उकारस्य, तद्वत् इति ज्ञातव्यम्। अवगच्छति किल? यस्। आम् महोदय। 2 into 3. 2 divisions based on the difference with the use of nose. With the use of nose, without the use of nose, nasal. And 3 due to the time difference in pronunciation. And 3 because of the swara, the sthana bhaga krita bheda. So akara, if you take, that will have 2 into 3, 3 into 2 into 3, 6, 6 into 3, 18 forms of akara. अकारस्य कति रूपाणि सन्ति? 18 रूपाणि सन्ति। तत्र पश्यतु कथं भवति। प्रत्येकं पदानां कति रूपाणि भवन्ति इति। नासिकाकृतभेदः, कालकृतभेदः। अत्र नासिकाकृतभेदः अननुनासिका, नॉन नेसल्। कालकृतभेदः ह्रस्वः। स्थानभागकृतभेदः उदात्तः अनुदात्तः स्वरितः। इदानीम् अननुनासिकह्रस्वः उदात्तः 1, अननुनासिकह्रस्वः अनुदात्तः 2, अननुनासिकह्रस्वः स्वरितः 3। तद्वदेव दीर्घस्यापि अननुनासिक दीर्घ उदात्तः 4 means fourth type। अननुनासिक दीर्घ अनुदात्तः 5th type। अननुनासिक दीर्घ स्वरितः 6th type 6। अनन्तरं तद्वदेव प्लुतः अपि अननुनासिका प्लुतः उदात्तः, अननुनासिका प्लुतः अनुदात्तः, अननुनासिका प्लुतः स्वरितः इति कति रूपाणि सन्ति? 9 रूपाणि सन्ति। तद्वदेव अनुनासिका अपि। अत्र अननुनासिका, तद्वदेव अनुनासिका। अनुनासिका ह्रस्वः उदात्तः, अनुनासिका ह्रस्वः अनुदात्तः, अनुनासिका ह्रस्व स्वरितः। अनन्तरम् अनुनासिका दीर्घ उदात्तः, अनुनासिका दीर्घ अनुदात्तः, अनुनासिका दीर्घ स्वरितः, अनुनासिका प्लुतः उदात्तः, अनुनासिका प्लुतः अनुदात्तः, अनुनासिका प्लुतः स्वरितः इति वर्णानां कति रूपाणि सन्ति? 18 रूपाणि, 18 सवर्णरूपाणि सन्ति। उदाहरणं पश्यामः। अत्र अस्ति, यदि अकारस्य कति रूपाणि सन्ति? 7 रूपाणि। अनुनासिका दृष्ट्या अकारः तु अनुनासिका, कालकृतभेदः ह्रस्वः, उदात्तः तु एतावत् भवति अ इति। तद्वदेव अननुनासिका ह्रस्व अकारः अनुदात्तः, अननुनासिका
ह्रस्वाकारः स्वरितः उपरि रेखा अस्ति तद्वदेव अननुनासिका दीर्घ अकारः आकारः उदात्तः आ भवति अननुनासिका आकारः अनुदातः आ इति अधः रेखा अस्ति अननुनासिका आकारः स्वरितः आ इति अस्ति तद्वदेव कृतानामपि कृतस्य अपि कृतस्वरूपमपि भवति कति रूपाणि 9 रूपाणि एतत्तु अननुनासिका दृष्ट्या 9 रूपाणि तद्वदेव अनुनासिकदृष्ट्या अपि यदि अनुनासिका अस्ति चेत् अनुनासिका ह्रस्वः उदात्तः इति भवति अनुनासिका ह्रस्वः अनुदातः अनुनासिका ह्रस्वः स्वरितः इति कति रूपाणि 18 रूपाणि सन्ति एतावदेव इकारस्य उकारस्य अपि तेषामपि ज्ञातव्यम् 18 सवर्णाः सन्ति इति अवगच्छन्ति तदेव अत्र दत्तं पठामः पुनः सर्वे स्वराः द्विविधा विभक्ताः अनुनासिकाः अननुनासिकाः इति नासिकायाः साहाय्येन इत्युक्ते मुखसहितनासिकया साहाय्येन उच्चार्यमाणाः स्वराः अनुनासिकाः एकं सूत्रमस्ति अनुनासिकः कः इति सूत्रं जानाति किं सूत्रम् इति पार्वती जी अनुनासिका संज्ञा अस्ति एकं सूत्रम् अस्ति मुखनासिका वचनः अनुनासिकः इति मुखसहितनासिकया उच्चार्यमाणाः स्वराः अनुनासिकाः भवन्ति यदि नासिकायां साहाय्यं नास्ति चेत् अननुनासिका भवति न अनुनासिका नञ् तत्पुरुषसमासः न अनुनासिका अननुनासिका भवति नेसल् नान् नेसल् नासिकायाः साहाय्येन उच्चार्यमाणाः स्वराः अनुनासिकाः यदि नासिकायाः साहाय्यं नास्ति न आवश्यकं चेत् अनुनासिका भवन्ति नासिकां विना उच्चार्यमाणाः स्वराः अननुनासिकाः तेषां कोऽपि चन्द्रबिन्दुचिह्नं न भवति मार्गेश्वरसूत्रे अपि अनुनासिक अकारः अस्ति कुत्र अस्ति मार्गेश्वरसूत्रे अपि अस्ति पूर्वे प्रतिकक्षायाम् अस्माभिः पठितानि मार्गेश्वरसूत्राणि वयं जानीमः एव सम्यक् कुत्र अस्ति लन् हयवर लन् इति षष्ठमसूत्रे अस्ति लन् तत्र लकारः अकारस्य उपरि चन्द्रबिन्दुः अस्ति किल लन् अनुनासिक अकारः केवलं तत्र एव अनुनासिका अस्ति मार्गेश्वरसूत्रे तस्यापि संज्ञा भवति तस्मिन् विषये पश्यामः अनन्तरम् अत्र तद्यथा चन्द्रबिन्दुः अस्ति उपरि इ ओ नासिकया सहायेन उच्चार्यमाणाः स्वराः एते अ इ ओ इति उपरि चन्द्रबिन्दुः अस्ति किल मुखसहितनासिकया एव उच्चारणं भवति इत्यादि अनुनासिकः इति दर्शयितुं चन्द्रबिन्दु चिह्नम् उपयुज्यते नासिकायाः साहाय्यं विना उच्चार्यमाणाः स्वराः अननुनासिकाः भवन्ति तद्यथा अ इ उ इत्यादि एवं च स्वरवर्णेषु एतावन्तः प्रकाराः भवन्ति तदेव दृष्टम् अस्माभिः वर्ड् डाक्युमेण्ट् स्वराः ह्रस्वः दीर्घः प्लुतः इति स्वरस्य प्रत्येकं ह्रस्वः दीर्घः प्लुतस्य उदात्तः अनुदातः स्वरितः इति विभाजनं भवति अनन्तरम् अनुनासिका अननुनासिका इति
नासिका कृतभेदः अस्ति। संहत्य कति वर्णाः सन्ति, प्रत्येकं वर्णस्य कति रूपाणि सन्ति? 18 रूपाणि सन्ति। इत्थं ह्रस्वः दीर्घः पुत्तः एकैकः अपि षोढ विभक्तः डिवैडेड इंटू 6 टाइप्स। ह्रस्वः उदात्तः अनुनासिकः, ह्रस्वः उदात्तः अनुनासिकः, दीर्घः उदात्तः अनुनासिकः, दीर्घः उदात्तः अननुनासिकः इत्येवं क्रमेण एकैकस्य कति भेदाः सन्ति? 18 भेदाः सन्ति। तत्र अकारः, इकारः, उकारः, ऋकारः एतेषां वर्णानां कति भेदाः सन्ति? 18 भेदाः सन्ति। अनन्तरं ऋकारस्य कति भेदाः सन्ति? ऋकारस्य तथा लकारस्य। ऋकारस्य तु ह्रस्वः दीर्घः अपि अस्ति, ऋकारः अस्ति, ऋकारः अपि अस्ति, किन्तु लकारस्य दीर्घ अस्ति वा? दीर्घरूपं नास्ति। संस्कृते लकारस्य दीर्घरूपं नास्ति। अयुवन् ऋलुक् एव, तत्र केवलं ह्रस्वः एव, लकारस्य दीर्घरूपं नास्ति। ऋकारः तथा लकारः तयोः सावर्ण्यत्वम् अस्ति इति वार्तिककारः वदति। ऋकारः तथा लकारः, लकारस्य दीर्घः नास्ति। अत्र पश्यतु, यदि दीर्घः नास्ति चेत् कति रूपाणि सन्ति लकारस्य? अत्र दीर्घः नास्ति लकारस्य, 3 - 1 केवलं 2 एव अस्ति। कालकृतभेदः तो 2 एव अस्ति। अतः कति रूपाणि सन्ति लकारस्य? 2 × 2 4, 4 × 3 12 भेदाः सन्ति। ऋकारस्य 12 भेदाः सन्ति, लकारस्य 12 भेदाः, तथा ऋकारः लकारः तयोः सावर्ण्यत्वम् अस्ति। इति चेत् ऋकारस्य कति सवर्णाः सन्ति? लकारस्य कति सवर्णाः सन्ति? तयोः सावर्ण्यत्वम् अस्ति। ऋकारस्य तथा लकारस्य सावर्ण्यत्वम् अस्ति। They are similar letters. So how many vedas are there for Rikara? How many vedas or savarnas are there for Likara? 18 12 ऋकारस्य 18 भेदाः। ऋकारः तथा लकारः तयोः सावर्ण्यत्वम् अस्ति। सावर्ण्यम् इत्युक्ते सवर्ण, सिमिलरिटी, सिमिलर लेटर्स्। लकारस्य 12 भेदाः सन्ति। अतः ऋकारस्य 18 + 12 30 रूपाणि सन्ति। तद्वदेव लकारस्यापि। ऋकार लकारयोः सावर्ण्यत्वम् अस्ति। अतः लकारस्य स्वस्य कति भेदाः सन्ति? 12, ऋकारस्य 18, संहत्य 30 भेदाः सन्ति। तदेव लिखितं पश्यतु। नंबर ऑफ savarna letters of Rikara is equal to 18 forms of Rikara plus 12 forms of Likara is equal to kati? 30 ऋकारस्य भेदाः सन्ति। तद्वदेव लकारस्यापि। ज्ञातं किम् इदानीं? यस्, वेरि गुड्। अत्र तदेव अत्र दत्तं पश्यतु। लकारस्य 12 भेदाः एव। किमर्थं 12 भेदाः एव? दीर्घः नास्ति, दीर्घरूपं नास्ति लकारस्य। दीर्घस्य लकारस्य अभावात् दीर्घस्य षड्भेदाः न वर्तन्ते। षड्भेदाः दीर्घस्य न भवन्ति। दीर्घदृष्ट्या षड्भेदः अस्ति किल, तद् न भवति लकारस्य। दीर्घः अनुनासिका उदात्तः, दीर्घः अनुनासिका स्वरितः, दीर्घः अनुनासिका अनुदात्तः, तद्वदेव अनुनासिका अपि। षड्भेदाः न वर्तन्ते लकारस्य। अतः एव 12 भेदाः। ए ऐ ओ औ एतेषामपि। अत्र वदतु, एकारस्य कति सवर्णाः अथवा कति रूपाणि भवन्ति? एकारस्य 12। किमर्थं 12? ह्रस्वः नास्ति। ह्रस्व
ऐ ए ऐ ओ औ ते ह्रस्वः वा दीर्घः वा प्लुतः वा? ए ऐ दीर्घ एव किल? दीर्घ एव दीर्घ नास्ति एव। ए इस् ह्रस्व द्विमात्राकालेन उच्चार्यमाणाः अक्षराणि एतानि संयुक्त अक्षराणि ए अस्ति। ए इति ह्रस्वः नास्ति। ए ऐ ओ औ इति द्विमात्रा अस्ति, ह्रस्वः नास्ति। अतः एकारस्य कति रूपाणि भवन्ति? यदि 12 द्वादश तद्वत् एकारस्य ह्रस्वस्य अभावात् षड्भेदाः न वर्तन्ते। अतः एकारस्य कति रूपाणि भवन्ति? 12। तद्वदेव ओकारस्य, तद्वदेव ऐकारस्य, तद्वदेव औकारस्य अपि प्रत्येकं संयुक्त व्यञ्जनानां संयुक्त अक्षराणां 12 एव भेदाः भवन्ति। अत्र एकं प्रश्नं पृच्छामि, वदतु। एकारः ऐकारः तयोः मध्ये तयोः मध्ये सावर्ण्यत्वम् अस्ति वा? तद्वदेव ओकारः औकारस्य अपि। ए इति एकारस्य उच्चारणस्थानं तु कण्ठतालु, ऐकारस्यापि कण्ठतालु। किमर्थं सावर्ण्यत्वं नास्ति तयोः मध्ये? तद्वदेव ओकारः तथा औकारस्य। यदि सावर्ण्यत्वम् अस्ति चेत् कति रूपाणि भवन्ति एकारस्य? एकारस्य 12 तथा ऐकारस्य अपि 12। संहत्य कति? 24 भेदाः सन्ति, किन्तु अत्र 12 भेदाः एव अस्ति इति लिखितं। तद्वदेव ओकारः तथा औकारस्य अपि। किमर्थं 24 भेदाः न सन्ति? किमर्थं केवलं 12 भेदः एव अत्र? एकार ऐकारयोः मध्ये सावर्ण्यं नास्ति। सावर्ण्यत्वं नास्ति। दे आर् नाट् सिमिलर्। किमर्थं कथं ज्ञातुं शक्यते? एकारस्य उच्चारणस्थानं कण्ठतालु, ऐकारस्य अपि उच्चारणस्थानं कण्ठतालु एव। एदैतोः कण्ठतालु इति वयं जानीमः एव। तद्वदेव ओदौतोः कण्ठ ओष्ठम् इति। किमर्थं? एफर्ट् भेदः अस्ति न उच्चारण प्रयत्नमपि सामान्यमेव। प्रयत्नमपि उच्चारणस्थानं तथा प्रयत्नं। यदि उच्चारणं तथा प्रयत्नं सामान्यं भवति चेदेव सावर्ण्यत्वम् अस्ति इति वक्तुं शक्यते। अत्र एकारः तथा ऐकारस्य उच्चारणस्थानं तथा प्रयत्नमपि सामान्यमेव। किमपि सामान्यत्वं नास्ति इति वदति। यदि सावर्ण्यत्वम् अस्ति चेत् इदानीं शृणोतु। यदि सावर्ण्यत्वम् अस्ति चेत् किमर्थं मार्गेश्वरसूत्रे एकारः एकारस्य तथा ऐकारस्य पृथक् दृश्यते? एवम् अस्ति। यदि एकार ऐकारयोः सावर्ण्यत्वम् अस्ति चेत् ऐकारः न भवति, किन्तु ऐकारः इति सूत्रे अस्ति एव। यदि ऐकारः एकारस्य सवर्णः चेत् ऐकारः अत्र सूत्रे न भवति, भवितुं न शक्यते। औकारस्य अपि तथा एव। किमर्थम् ऐकारस्य न भवति? सावर्ण्यत्वम् अस्ति चेत् ऐ औ इति चतुर्थसूत्रस्य आवश्यकं नास्ति। अवगच्छति किल? Understand what I am saying? Yeah. I and O, if I is Savarna to A, if O is Savarna to O, Savarna means similar forms. When do you call it a similar? Only when the Asya, that is Uchcharanasthanam and Prayatnam are similar, then only you can call the letters as Savarna. If A and I got same Uchcharanasthanam, Kanta Talu, and same Prayatna also. O also same thing only, Kanta Oshtam, and as well as Prayatna also is same.
If they are same, they are Savarna letters need not be mentioned should not be mentioned. See, if Savarna letters to be mentioned, then Akara, then Panini Maharshi should have written all the 18 forms of Akara, Ikara, Ukara, and 30 forms of Rikara, Likara, but he has not done. What he has done for Ekara and Aikara. Ekara written separately, Aikara written separately. Etadeva pramanam tayogo savanitam nasti iti. Mageshwara sutram eva pramanam एकारस्य तथा ऐकारस्य तयोगो मध्ये सावन्यत्वं नास्ति. यद्यपि उच्चारणस्थानं तथा प्रयत्नं समानः भवति तथापि सवर्णौ न भवतः. तद्वदेव ओकारः औकारस्यापि. Understand what I am telling? The sutram is a pramanam. Sutram is a pramanam which tells that A and I are not similar, even though it fulfills the condition of this the savarnatvam. What is the condition? Ucharana sthanam and prayatnam should be same. Then only two letters can be said to be similar. But here, since Panini Maharshi has mentioned specifically these letters, therefore there is no savarnatvam. They are not savarna to each other. Therefore, A, O, I, O iti. Follow? Yes, Ji. Yes, Anji. So therefore, ekarasya kati rupani santi, kati savarnaha santi? Kevalam dvadasha vedaha eva vartante. Ekarasya tata aikarasya tadvateva okarasya tata aukarasya. Tadeva atrapi dattam pashyatu. Asmin document api asti. Note. A, I, O, Au do not have short forms. Tasva krita vedaha नास्ति अतः केवलं 12 रूपाणि एव सन्ति. A and I are not savarna letters. O and O are not savarna. Now, दीर्घस्य A, I, O, औ एतेषामपि 12 एव भेदाः तेषां ह्रस्व अभावात्. इदानीं व्यञ्जनानि व्यंजन स्वयं अभिव्यक्तुं न शक्यते. अन्वक् भवति इति व्यञ्जनं स्वयं राजन्ते स्वराः. अन्वक् भवति इति व्यञ्जनं स्वयं तेषाम् उच्चारणं न भवति कर्तुं न शक्यते. व्यञ्जनानि कति विधानि? द्विविधानि भवन्ति. 2 types in general. वर्गीय व्यंजनानि क्लास कॉन्सोनेंट्स, अवर्गीय व्यंजनानि नॉन क्लास कॉन्सोनेंट्स. वर्गीय व्यंजनम अवर्गीय व्यंजनम इति द्विविधानि भवन्ति. पंचसु वर्गेषु यानि व्यंजनानि विभक्तानि तानि वर्गीय व्यंजनानि इति कथ्यन्ते. पंचसु वर्ग 5 क्लास. पंचसु वर्गेषु so class consonants 5 class kavargah chavargah tavargah tavargah pavargah इति वर्गीय व्यंजनानि कति सन्ति? पंच वर्गीय व्यंजनानि. प्रत्येकं वर्गे कति व्यंजनानि सन्ति? 5 संहत्य 25 व्यंजनानि सन्ति. अवर्गीय व्यंजनानि अन्ये अन्तस्थः अस्ति य र ल व तथा उष्णवर्णः अपि श ष सः अवर्गीय व्यंजनानि कति अस्ति? 8. संहत्य कति व्यंजनानि? 30 व्यंजनानि सन्ति. यद्यपि ककारः इत्येव वर्णः, यद्यपि तथापि स्वरं विना व्यञ्जनस्य उच्चारणं प्रायः न भवति. इत्यतः अकारेण सह क इति आदिक्रमेण व्यञ्जनानि लिख्यन्ते. अत्र पश्यतु, क अस्ति, अधः चिह्नमस्ति किल? अधः कथम् उच्चारणं भवति? ककार तु न उच्चारणं तस्य वर्णस्य. व्यञ्जनस्य उच्चारणं कर्तुं शक्यते वा पृथक्? केवलं व्यञ्जनस्य निर्देशार्थं क इति लिखित्वा अधः एतत् चिह्नं भवति. आङ्ग्लभाषायां नेदर्स्ट्रोक् इति वदति.
ककार nether stroke. NETHER nether stroke संस्कृते तस्य नाम अहं न जानामि हलन्त न महोदय हलन्त अलन्त अलन्त संस्कृत पदं किम् अलन्त न जानामि नेदर् स्ट्रोक् इति आङ्ग्लभाषायां जानामि तस्य नाम किम् इति पश्यामि अत्र एतत् न अण्डर्स्कोर् एतत् तु नेदर् स्ट्रोक् भवति तस्य उच्चारणं न भवति केवलं निर्देशार्थमेव वयं एतावत् वदामः ककारः इति कारप्रत्ययं योजयित्वा ककारः चकारः पकारः इति वयं वदामः किन्तु ककारः तस्य उच्चारणं न ज्ञातव्यं व्यञ्जनस्य उच्चारणं कथं भवति इक् इति केचित् वदन्ति तत्तु अशुद्धः एव ये तमिळ् भाषां जानन्ति ते वदन्ति इक् उक् तत्र इ इति स्वरः अस्ति किल स्वरः पूर्वं भवति इकारः तु स्वरः एव तस्य उच्चारणं भवति व्यञ्जनम् इत्युक्ते स्वयं न तस्य उच्चारणं न भवति तदेव व्यञ्जनम् अन्वक् भवति व्यञ्जनं यदि इक् पूर्वे योजयित्वा इक् इति उक्ते चेत् तत्तु अशुद्धः एव ककारः एव तस्य निर्देशार्थं ककारः इति वक्तुं शक्यते तस्य केवलं व्यञ्जनस्य उच्चारणं न भवति किन्तु अत्र क ख घ घ न इति लिखितं किल क ख किमर्थम् अत्र अकारः योजयित्वा लिखितं केवलम् उच्चारणार्थमेव यदि अकारः योजयति चेत् का भवति आकारः चेत् का भवति इकारः की भवति ईकारः की भवति एतावत् भवति तदेव अत्र दत्तं तथापि स्वरं विना व्यञ्जनस्य उच्चारणं प्रायः न भवति इत्यतः अकारेण सह कोऽपि स्वरेण सह अकारेण सह क इत्यादि क्रमेण व्यञ्जनानि इत्यर्थे तदेव सूत्रे अपि पाणिनि मागेश्वरसूत्राणि तत्रापि पश्यतु हयवरड् ह इति हकारः प्लस् अकारः स्वरः अस्ति किमर्थम् अकारः अस्ति सूत्रे केवलम् उच्चारणार्थमेव यकारः प्लस् अ या भवति हयवरड् वकारः प्लस् अ अकारः तु केवलम् उच्चारणार्थमेव अत्र अस्ति हयवरड् लन् इति किमर्थं स्वरेण विना उच्चारणं न भवति तेषां व्यञ्जनेषु य व ल एतेषां त्रयाणाम् एतत् पश्यतु एतेषां त्रयाणाम् अनुनासिकभेदाः अपि वर्तन्ते व्यञ्जनेषु य व ल केवलम् एते त्रयः त्रयाणाम् अन्तस्थानाम् एव अनुनासिकभेदाः सन्ति What is the meaning? Anybody? Repa doesn't have a monastic. Very good. Repa doesn't. Ya upari chandrabindu. Kila bhavitum shakyate. Yata Magheshwar Sutra lan iti asti kila lan. Tad chanyora vrani mage अस्माभिः chanting class कक्षायां दृष्टमेव तत् संयो यकारस्य अनुनासिक भेदः अस्ति या लिखित्वा उपरि चन्द्रबिन्दुः भवति अनुनासिका तद्वदेव वकारस्यापि लकारस्यापि रेपस्य न भवति अतः अनुनासिक कृत भेदः अस्ति या इति अनुनासिक भेदाः वर्तन्ते तदेव दत्तम् अत्र पश्यतु अनुनासिक भेदेन यवलाः द्विधाः सिद्धान्तकौमुदी अनुदित् सवर्णस्य च प्रत्ययः ओके पश्यतु य व ल एते वर्णाः अपि सन्ति अतः य व ल एते त्रयः वर्णाः अनुनासिकाः अपि सन्ति अननुनासिकाः अपि सन्ति अन्येषु हल्वर्णेषु एवं विभागः नास्ति रेपस्य नास्ति रेपस्य सवर्णः नास्ति
यकारस्य अस्ति वकारस्य अस्ति तथा लकारस्य एव अनुनासिककृत नासिकाकृतभेदः अस्ति. Understand? Kameshwari, is it clear? Yes, sir. Very good. Anji. Only for the three letters ya, va, la, we have got Anunasika Veda, not for any other letters. You may ask how Anunasika Veda is possible for a consonants. Yes, it is possible only for these three semi-verbals. These, because they are semi-verbals, that is why they have. What do you mean by semi-verbals? They are semi, you can call semi-verbals or you can call semi-consonants. They are in between. That way, antastaha, ante tishtanti, antastaha. You cannot classify them as completely as vowel, completely as consonant. They are in between. That is why they are called semi-verbals. Don't ask why they are not called semi-consonants. They are called semi-verbals. That's all. Because they are semi-verbals, therefore, this Anunasika Veda is possible. Therefore, Sir, yeah. Like E is what I read. Ya is E plus A like that, and Y is like U plus A. That's what it is. Yes. Yes. Yeah. That is Sandhi and Sandhi you are telling, right? So Yes. yeah. Similarly, A is when we say Ikara plus Akara, that's why it's called Sanyukta Aksharamiti. Yeah. Yes. So therefore they are called semi-vowels. Therefore, they can have the Nasika Krita Veda. So that's why with Anunasika, without Anunasika. This Anunasika, the usage you will see in Veda. In Veda, that is in fact we have seen in the Sandhi context. What is Sandhi context? Anuswarasya yehi parasavarnaha. Anuswarasya yehi parasavarnaha iti sutram dristameva anuswarasya sthane pare vidyamanasya yehi ityukte yakaratadabhya kapai iti sutra paryantam ete varnaha santi yadi kopi varnaha agachati chet yakarah agachati chet kibhavati anuswarasya ya iti bhavati pavitam shakyate. So we'll see that sutra, don't worry. We know that rule. Remember the rule? When Anuswara is followed by a letter, Anuswara will be replaced by what? The corresponding Savarna. corresponding of the A letter. The same thing. Suppose if Yakara follows Anuswara, what is the Anunasika component of Yakara? Yeah, that will be the replacement optionally. This is optional. Anuswara say Yai Parasavarnaha is optional. Okay. Understand? Anji. Now, Atra Manjushayam किंचित् दत्तं वर्णस्य निर्देशार्थं वर्णात् परं कार इति उच्यते. ककारः यकारः तकारः वर्णस्य निर्देशार्थं केवलं निर्देशार्थं. निर्देशार्थं मीन्स् वाट्? टु पायिण्ट् औट्, टु स्पेसिफै, नाट् फार् उच्चारणार्थं. निर्देशार्थम् एव कार इति प्रत्ययः अस्ति. प्रत्ययः योज्यते. तद्यथा अवर्णः इति वक्तुम् अकारः एवम् इकारः हकारः इत्यादि. किन्तु रेप न रवर्णस्य रेपवर्णस्य निर्देशः रेफ तथा रकारः इति शब्दद्वयेनापि क्रियते. रकारः इति अशुद्धः भवति. केचित् वैयाकरणाः वदन्ति रकारः इति रकारः अशुद्धः भवति इति केचित् वैयाकरणाः वदन्ति. केवलं रेपः एव. तत्र फुट्नोट् दत्तं. वर्णात् कारः वा रादिपः वा वासरूपविधिना कार प्रत्यय भवति. बालमनोरमा इति व्याख्यानम् अस्ति. वयं जानीमः, पूर्वकक्षायां पठितमेव. सिद्धान्तकौमुदी सूत्रसंज्ञा. वर्णात् कारः रादीपः वा रेपात् परः कार प्रत्ययः विकल्परूपेण भवितुं शक्यते. अतः रकारः इति सिद्धान्तकौमुद्याः व्याख्यानम् अस्ति. बालमनोरमा तत्र अस्ति. रकारः अपि भवितुं शक्यते, किन्तु रेपः इति वयं वदामः. अनन्तरम् अयोगवागाः इत्युक्ते किम्? अयोगवागाः फुट्नोट् अस्ति. मार्गेश्वरसूत्रे अनुक्तत्वात् अयोगाः प्रयोगं भगन्ति निर्भगन्ति इत्यतः वागाः इत्युक्ते
वक् धातोः एव भवति वागः इति पदं वगन्ति इति वादाः वगन्ति निर्वहन्ति नागेश्वरसूत्रे अनुक्तत्वात् अयोगाः तेषां प्रयोगं वहन्ति निर्वहन्ति इत्यतः वागाः अयोगाश्च ते वागाश्च अयोगवागाः कः समासः इतरेतर द्वन्द्वसमासः द्वन्द्वसमासः। अयोगाः ते अयोगाः स्वयं न भवितुं शक्यते किन्तु आवगन्ति स्वरः आवगन्ति तान् अतः वागाः अयोगवागाः इति ते के पश्यतु वागाः चत्वारः भवन्ति ते अनुस्वारः विसर्गः जिह्वामूलीयः उपत्मानीयः इति स्वराणाम् उपरि बिन्दुरूपेण चिह्नेन लिख्यते तदेव अनुस्वारः अनुस्वारः इत्युक्ते डाट् उदाहरणम् अम् इम् उम् इत्यादि स्वरेभ्यः परं केवलं स्वरेभ्यः एव स्वरेभ्यः परं बिन्दुद्वयं कॉलन लिख्यते तदेव विसर्गः अन्यनाम किं विसर्गस्य अन्यनाम किं विसर्गस्य अन्यनाम अपि अस्ति पूर्वकक्षायां दृष्टमेव विसर्गस्य अन्यनाम विसर्जनीयः विसर्गस्य विसर्जनीयः इति अन्यनाम अपि अस्ति विसर्जनीय अकुकविसर्जनीयानां कण्ठः तत्र विसर्जनीयः इत्युक्ते किं विसर्गः एव विसर्गस्य एव नाम विसर्जनीयः पाणिनिमहर्षिणा सूत्रे विसर्जनीयः इति पदस्य एव उपयोगं कृतं न विसर्जनीयस्य सः सम्यक् तदपि सूत्रमेव विसर्जनीयस्य स्थाने कदा भवति विसर्जनीयस्य सः इति आदेशः कर् परे करावसानयोः विसर्जनीयः करावसानयोः विसर्जनम् अपि सूत्रमस्ति विसर्जनीयस्य सः इत्यपि सूत्रमस्ति अष्टमाध्याये तृतीयपादे चतुर्त्रिंशत् सूत्रमस्ति विसर्जनीयस्य सः इति करवसाने विसर्जनीयः तु 8315 15 सूत्रं करावसानयोगो किं भवति रेपस्य स्थाने विसर्जनीयः आदेशः भवति इति पाणिनिमहर्षिणा विसर्जनीयः इति पदस्य एव उपयोगं कृतं सूत्रपाठे विसर्गः इति अपि तस्य नाम एव विसर्गः अथवा विसर्जनीयः स्वरेभ्यः परमेव भवति अनन्तरं जिह्वामूलीयः यदि ककारे खकारे वा परे ककारे खकारे वा परे कस्मात् परे कोपि when do you call jiह्वामूलीय what do you call jiह्वामूलीय विसर्गस्य ककारे अथवा खकारे परे अयं विसर्गः जिह्वामूलीयः इति उच्यते तेषां रूपं कथं भवति तेषां चिह्नम् अर्धविसर्गसदृशम् अर्धविसर्गः एतदेव अर्धविसर्गः तदेव शिक्षासूत्रे अपि जिह्वामूल्यस्य जिह्वामूल्यम् इति दत्तं वयं जानीमः एव जिह्वामूल्यस्य जिह्वामूल्यं रूट ऑफ द जिह्वा द रूट ऑफ द टंग उपद्मानीयः विसर्गस्य परे खकारे अथवा फकारे परे विसर्गस्य उपद्मानीयः उच्चार्यते तदपि अर्धविसर्गसदृशं चिह्नं लिख्यते एताः एव अयोगवागाः अयोगाः च वागाश्च अयोगवागाः इति इतरेतर द्वन्द्वसमासः अनन्तरम् उच्चारणस्थानानि एतेषां वर्णानाम् उच्चारणं सप्तसु स्थानेषु भवति सप्तसु इत्युक्ते किं सप्त
सप्तसु स्थानेषु कति स्थानानि सप्तस्थानानि भवन्ति तानि कानि वदतु कोऽपि कण्ठः तालु मूर्धा दन्ताः अनन्तरं ओष्ठौ अस्ति नासिका अपि अस्ति पुरः अपि अस्ति पुरः इत्युक्ते चेस्ट् पुरः एतेषां वर्णानाम् उच्चारणं सप्तसु स्थानेषु भवति यस्मिन् प्रदेशे वर्णः अभिव्यज्यते इत्युक्ते उत्पद्यते where it is manifested उच्चार्यते इत्यर्थः यस्मिन् प्रदेशे in which place यस्मिन् प्रदेशे कण्ठादिस्थानेभ्यः प्रदेशेभ्यः वर्णाः अभिव्यज्यते उच्चार्यते सः प्रदेशः स्थानमिति कथ्यते स्थानं न स्थानी please don't get confused sthanam is different sthani is different sthani is a technical term sthanam is a place of pronunciation sthanam iti padasya iti sthanam iti स्थानम् इत्युक्ते उच्चारणस्थानं किन्तु पाणिनिमहर्षिणा आस्यम् इति सूत्रे उक्तं कुत्र कस्मिन् सूत्रे तुल्यास्य प्रयत्नम् आस्य पदस्य किमर्थम् आस्य उच्चारणस्थानं स्थानमेव सो अभिव्यक्तप्रदेशः वर्णानाम् अभिव्यक्तप्रदेशः एव स्थानं कण्ठः तालु इत्यादि सप्तस्थानानि च कण्ठः तालु मूर्धा दन्ताः ओष्ठौ नासिकाः पुरः जिह्वा कण्ठः 1 2 3 4 5 6 7 नासिका ओष्ठौ उरश्च कोऽपि वदति जिह्वामूलम् इत्यपि 8 स्थानानि इति कोऽपि वदति किन्तु कापि समस्या नास्ति सप्तस्थानानि उरः अपि अस्ति अत्र पश्यतु मञ्जुषायां दत्तं क्ष ज्ञात्र इत्यादयः पृथक् वर्णाः न एतदपि ज्ञातव्यम् संस्कृतपुस्तके क्ष ज्ञात्र इत्यपि एतेषां पृथक् किं वदति पृथक् specification is there in some books ksha gnatra they are not separate letters they are संयुक्ता व्यञ्जनानि नकार शकारस्य रूपं क्ष तद्वदेव ञकार तथा जकारस्य ज्ञ इति तकारः प्लस् रेप अत्र भवति इत्यादयः पृथक् वर्णाः न तकार शकारयोः संयोगेन क्ष इति तकार जकार ञकारयोः जकार प्रचकार I told the wrong way जकार ञकारयोः संयोगेन ज्ञ इति तकार रकारयोः रकारः इति रकारस्य प्रयुक्तं भवति अत्र रेप तकार रेपस्य अथवा रकारयोः कोऽपि दोषः नास्ति संयोगेन त्र इत्यादयः सिद्ध्यन्ति सम्यक् न इदानीम् उच्चारणस्थानानि विषये पश्यामः वर्णाः कति वर्णाः क्षम्यतां जी उरः means I don't Uraha means chest. What is the name of the python? Huh? Python. How does it move? How does a python move? Python, the snake, you know. Yeah. How does it move? It has got a name. What's the name? What's the name of the python? It is called Ura. Kakodara or something like that. It is python, something. Okay. This that which moves by chest. There's one name for this snake. Because snakes move by chest, they say. Uraha means chest. Okay. Thank you. What is it? Okay, because you asked, what is the Pradipadikam?
Anybody? Ura. Is it uru? It's trich. It can. Trich. How can be trich? No, I'm sorry. Like that. Uru. Now, what is the Pratipadika? What is Anta? Halanta or Ajanta? If it is Ajanta, what is? How does it? What is the Pratipadikam? How is it declined? We know it. Ura Rama Rama Bhavati. Rama Shabda. Ura. Sakarantaha. Ura Sab. Sakarantaha pullinga bhavati. Uraha uras. Not pullinga. Napumsakalinga bhavati. Uraha urasi uramsi iti bhavati. Not uraha uraha. Sakaranta shabda. Okay. Okay. Sakaranta. Eta manaha bhavati. Manaha manasi manamsi. Uraha urasi uramsi. Uraha urasi uramsi. Sakaranta shabda and napumsakalinga uras. Please note. Okay. Anyway. Varnaha atra pashyat. Varnaha footnote 19. Okay, that already we have seen. Varnaha. Varnaha footnote 19. Yeshaha sangraha. Vayam janimah eva shiksha sutrani paniniya शिक्षा सूत्राणि अकुत विसर्जनीयानां कण्ठः अत्र पश्यतु विसर्जनीयस्य पदस्य प्रयुक्तम् अस्ति अत्र विसर्जनीयः इत्युक्ते विसर्गः एव विजयशानां तालु ऋतुरसानां मूर्धा लुतुलसानां दन्ताः उपूपद्वानीयानां ओष्ठौ ञम ङ न नानां नासिका च एदैतो कण्ठतालु ओदौतो कण्ठोष्ठं कण्ठोष्ठम् अथवा किं भवति अत्र कण्ठ कः सन्धिः कण्ठः प्लस ओष्ठं विसर्गसन्धि न कण्ठ प्लस यदि कण्ठः प्लस ओष्ठं विसर्गसन्धि भवति किं चिन्तयित्वा वदतु कण्ठः प्लस ओष्ठं चेत् विसर्गस्य स्थाने कः आदेशः भवति यदि कण्ठः यकारस्य लोपः भवति कण्ठोष्ठं भवति कण्ठोष्ठं कदापि न भवति कण्ठोष्ठम् अत्र समासः द्वे पदे स्तः अत्र कण्ठ प्लस ओष्ठं कण्ठश्च ओष्ठश्च अथवा ओष्ठौ च कण्ठश्च ओष्ठौ च कण्ठोष्ठं समासः द्वन्द्व समासः एतत्तु समाहार द्वन्द्व समासः कण्ठोष्ठम् इति एकवचने अस्ति किल समाहार द्वन्द्व समासः पार्वती जी अस्ति वा ओके अत्र अस्मि ओके समाहार द्वन्द्व किल आम् कण्ठोष्ठ कण्ठ प्लस ओष्ठ इदानीं वदतु कः सन्धिः कण्ठ प्लस ओष्ठ कण्ठोष्ठ गुणसन्धिः गुणसन्धिः समासे वयं दृष्टम् अस्माभिः दृष्टमेव पूर्वं समासे किं भवति कण्ठ ओष्ठपदं परे अस्ति चेत् पररूप ओष्ठः परे अस्ति चेत् समासे विषये किं भवति पररूपं विकल्पेन भवति अतः एव कण्ठोष्ठम् आ प्लस ओ कः सन्धिः कामेश्वरी जी अकारात् अकारस्य परे वृद्धि संधिः भवति न गुणसन्धिः वृद्धि संधि अकारात् एचि परे पूर्वपर्यवस्थाने वृद्धिः आदेशः भवति यदि वृद्धिः भवति चेत् कण्ठौष्ठमेव भवितव्यं किल अत्र कण्ठोष्ठम् अस्ति अत्र समासविषये पररूपं विकल्पेन भवति कण्ठ प्लस ओष्ठम् ओकारः परः अस्ति पररूपं समासे विकल्पेन भवति अतः कण्ठोष्ठम् यदि कण्ठोष्ठं न इच्छति चेत् कण्ठौष्ठम् अपि भवितुं शक्यते कण्ठोष्ठम् अथवा कण्ठौष्ठं तत्र वृद्धि आदेशः भवति वयं जानीमः अकारात् एचि परे पूर्वपर्यवस्थाने वृद्धिः आदेशः भवति ओदौतोः कण्ठोष्ठम् अथवा ओदौतोः कण्ठौष्ठम् अपि वक्तुं शक्यते कोऽपि दोषः नास्ति अवगच्छन्ति सर्वे कंठ प्लस ओष्ठ इज समास प्लीज डोंट थिंक इट इज कंठ प्लस ओष्ठ समास
What samasa? Samahara Dvandva samasa. Samahara Dvandva samasa will have the word in Ekavachan. If it is Itaretra Dvandva samasa, Kanta plus Oshta, like Rama plus Lakshmana, Rama Lakshmana, now it will be there. When two things are there, it will be Dvivachanam. Here two things are there, Kanta plus Oshta. How can be Ekavachanam? If it is Ekavachanam, understand it is a different type. It is Dvandva samasa only, but it is Samahara Dvandva samasa. Okay. Therefore, it is samasa. Samasa is what? Ekapati bhavanam samasaha. They become one word. Sandhi doesn't make it one word. Please understand. Sandhi doesn't make two words into one word. Sandhi is just a euphonic combination. Just joining the two words and just joining. It's always separate only. Sandhi doesn't make two words into one word. Whereas samasa makes it. So ekapati bhavanam samasaha. So kanta plus oshtam, a plus o. Here, in samasa context, when oshta letter follows, that we have seen the rule before. Votoshtayoho. Otoshtayoho, iti sutramapi drishtameva purvam. So, if oshta or otva, the two, any of the word follows. Here, oshta is that is what we are interested. When oshta, the word follows what? Follows the akara. Then purva paryavasthane, that is okara, pararupam, vikalpena adesha bhavati. It is optional. So purva is akara, para is okara. In that case, okara can be the replacement, optional in the context of samasa. If you are, that is vikalpena. If you don't do it, pararupa adesha, then do vriddhi sandhi, because it is pararupa is vikalpa. Therefore, kantaushtam will come. Understand? हाँ जी. Yes जी. Yes. Yes. Can Kantaushtam also, no problem. No problem. Yes, yes. You can say kantaushtam also. Yes. Samase vikalpena bhavati. That pararupa santi. Otoshtayoho. Pakarasya dantoshtam. जिह्वामूल्ये च जिह्वामूल्यं नासिकानुस्वारस्य वयं जानीमः शिक्षाणि शिक्षा पाणिनीय शिक्षासूत्राणि अनन्तरं footnote 20-21 यद्यपि footnote 20 यद्यपि अचां कण्ठादिस्थानानि उच्यन्ते तथापि व्यञ्जनेतरेषु स्थानकरणे न वर्तते स्थानकरणयोगो व्यञ्जन विशेषधर्मत्वात्. एतानि सन्ति अत्र तेषाम् उच्चारणस्थानम् उत्पत्तिस्थानि कण्ठः स्निग्धतालु. तदेव शिक्षा सूत्रे सूत्ररूपेण दत्तम् अकुगविसर्जनीयानां कण्ठः इति. अत्र आ इति युक्ते सर्वे 18 सवर्णाः किन्तु भाषायां तु अनुनासिकस्य तथा प्लुतानां प्रयोजनम् उपयोगम् अधिकं नास्ति. अतः केवलं ह्रस्व आकारः दीर्घ आकारः ह्रस्व अकारः दीर्घ आकारः एव. अनन्तरम् अत्र दत्तं विसर्गः अनुस्वारः इति अह अपि अस्ति, कोऽपि दोषः नास्ति. अकारः इत्युक्ते 18 सवर्णानाम् अनन्तरं ख ख ग घ ङ इति प्रथमवर्गस्य 5 व्यञ्जनानि. तदेव कु इति पदेन ज्ञातुं शक्यते. अ खु ह ऊष्मवर्णः अस्ति. तत्तु कण्ठः एव विसर्जनीय अकुगविसर्जनीयस्य. अत्र जिह्वामूल्यम् इति दत्तं, तत्तु विसर्जनीयः एव. अकुगविसर्जनीयस्य उच्चारणस्थानं तु कण्ठः भवति. तद्वत् एव इचु येषाणाम् इकारः इत्युक्ते विवर्णस्य. विवर्णः इत्युक्ते तेषां सवर्णानामपि ग्रहणं भवति. विवर्णस्य तथा चवर्गस्य. चवर्गे 5 व्यञ्जनानि सन्ति किल, तेषां तथा य इति अन्तस्थः सन्ति शकारस्य. ऊष्मवर्णः शकारः अस्ति, तेषाम् उच्चारणस्थानं तालु. अत्र पश्यतु, यकारः अन्तस्थः, शकारः ऊष्मवर्णः. किन्तु कोऽपि अन्तस्थानां कण्ठ उच्चारणस्थानं कण्ठः न भवति. यकारस्य य ब र ल इति अन्तस्थः किल, तेषां
उच्चारणं कण्ठात् न भवति। इत्युक्ते कोऽपि कण्ठस्थ कण्ठ अन्तस्थः नास्ति। कोऽपि कण्ठ अन्तस्थः, कण्ठात् उत्पद्यमानः अन्तस्थः नास्ति। कण्ठात् उत्पद्यमानः अन्तस्थः नास्ति। अनन्तरम् अत्र पश्यतु एकं विषयमपि, ञकारः अस्ति किल, पञ्चम व्यञ्जनं, पञ्चमवर्णः ञकारः अत्रापि न। तेषां मुख्य उच्चारणस्थानं कण्ठः, तद्वदेव ञकारस्यापि तालु, किन्तु तत्तु पञ्चमवर्णः किल, अतः नासिकायाः अपि उपयोगं भवति। अतः कण्ठः प्लस नासिका, तद्वदेव ञकारस्यापि तालु प्लस नासिका। नासिका अनुस्वारस्य नासिका, ञामाङ्गानां नासिका च इति अपि सूत्रमपि शिक्षासूत्रमपि दृष्टमेव किल। पञ्चमवर्णानाम् उच्चारणस्थानं नासिका, प्रत्येकवर्गस्य पञ्चमवर्णानाम् उच्चारणस्थानं वर्गस्य उच्चारणस्थानं प्लस नासिका अपि। अतः ञकारस्य नासिका प्लस तालु भवति। तद्वदेव ऋकारः, ऋटुरषाणां मूर्धा, ऋकारः तेषां सवर्णाः, अनन्तरं तवर्गस्य तथा रेपस्य, अनन्तरं शकारस्य मूर्धा भवति। अत्रापि मूर्धनि नकारः अस्ति किल, तत्र उच्चारणस्थानं किं, मूर्धा प्लस नासिका। नासिकायाः उपयोगं कृत्वा साहाय्यम् अत्र भवति। यद्यपि मूर्धा एव उच्चारणस्थानं, किन्तु नासिका अस्ति किल, तत्तु पञ्चमवर्णः, अतः नासिकायाः साहाय्येन उच्चारणं भवति। अतः मूर्धा प्लस नासिका इति ज्ञातव्यम्। तद्वदेव लकारः, लुतुरसानां दन्तः इति। इत्युक्ते तेषां सवर्णानां करणं भवति। अनन्तरं तवर्गस्य तथा लकारः सकारस्य दन्ताः इति। उपपद्मानीयानाम् ओष्ठौ, उकारः तथा पवर्गः पु। पवर्गः इति वयं जानीमः, पु इति तस्य सूत्ररूपेण भवति, पु पु चु टु तु इति। उपद्मानीयः इत्युक्ते अर्धविसर्गः। यदि विसर्गात् परे पकारः फकारः आगच्छति चेत् विसर्गस्य अर्धविसर्गरूपं भवति। तद् ओष्ठौ, तेषाम् उच्चारणस्थानम् ओष्ठ भवति। पञ्चमवर्णः, वर्गाणां पञ्चमवर्णा व्यञ्जनानि ञ इति। तेषाम् उच्चारणस्थानं कण्ठादिस्थानैः सह नासिका अपि। अतः स्थानद्वयम् अस्ति, कण्ठादिस्थानैः सह नासिका अपि अस्ति। एदैतोः कण्ठतालु वयं जानीमः। एदैतोः एकारः तथा ऐकारः, तयोः उच्चारणस्थानं कण्ठतालु, अतः स्थानद्वयम् अस्ति। स्थानद्वयम् अपेक्षितं। प्रथमस्थानः तु कण्ठः। कण्ठात् आरभ्य कुत्र तस्य समाप्तं भवति उच्चारणं, तालु। कण्ठात् आरभ्य तालु पर्यन्तं, तालु एव अन्तिम उच्चारणस्थानं, प्रथम अथवा आरम्भ उच्चारणस्थानं तु कण्ठः। कण्ठात् आरभ्य तालौ तत्र समाप्तिः भवति। अतः एव स्थानद्वयमस्ति, एदैतोः कण्ठतालु इति। किन्तु अकारस्य केवलम् एकमेव उच्चारणस्थानम्, इकारस्यापि एकमेव, तद्वत् उकारस्यापि ऋकारस्यापि। अतः एव तेषां नाम किम्, अ इ उ ऋ अक् इति मार्गेश्वरसूत्रे वयं जानीमः। अ इ उ ऋ तेषां नाम अस्ति। पूर्वं बहुकालात् पूर्वम् एकदा अस्माभिः दृष्टं। तेषां नाम किं, तेषां स्वराणां नाम किम्? What is the name of those vowels? A, I, U, R, L. A, I, U, R, L. What is the name of these vowels?
We have seen long back in the beginning. Okay, what is the name of A, I, O, O? What is the name? Can you all hear me? H. Yes. What is the name of A, I, O, O? Sanyukta Akshara. Right? संयुक्त अक्षराणि अथवा संयुक्त स्वराः अथवा मिश्र स्वराः अथवा मिश्र ए ऐ ओ औ संयुक्त अथवा मिश्र इत्युक्ते वर्णानां मिश्रः कण्ठात् आरभ्य तालौ तस्य समाप्तः भवति अतः मिश्र स्वराः किन्तु अकारस्य इकारस्य तथा ऋकारस्य उकारस्य तेषाम् उच्चारणस्थानं कथं भवति उच्चारणसमये कथं भवति उच्चारणस्थानं समानः भवति they originate only from the respective place of pronunciation. That's why they are called samana swaraha, amishra swaraha. You remember these names? All these things we saw when we learned aksharas. Aksharani, that is means in the beginning, very beginning. Okay. Anybody remember the name? Vasantiji? Yeah. Mishra, you remember Mishra? Mishra swara, samana swaraha, sanyukta swaraha iti. A, I, O, Au, sanyukta swaraha. Ak, that is pratyahara, whatever the letters are there, they are samanya swaraha athava amishra swaraha. Amishra swaraha. Mishra swaraha is mix of two ucharana sthanam mishra. People have the name Mishra, Amit Mishra. Mishra is mixture. So Mishra is mixture of two ucharana sthanam, like A, I, O, O. A is kanta and talu. O is kanta, oshta, like that. Whereas ak, the pratyakara ak, a, I, U, R, L. A means a, I, U, R, L. These vowels are called samana swaraha athava amishra swaraha. No mixture of the ucharana sthanam. Their ucharana sthanam remains the same throughout their pronunciation. That is why they are called samana swaraha athava amishra swaraha iti. Understand? Yes. Yes, sir. Then vakarasya ucharana sthanam vakarasya danta oshtam iti dvayoho iti sthanadvayam asti dvayoho sthanam apekshitam. Anantaram अनुस्वारस्य उच्चारणस्थानं किं नासिका अत्र पश्यतु एतेषु हकारस्य उरः स्थानं भवति कथं तस्य उच्चारणं भवति न म ह्य ह्र ह्ल ह्व अत्र हकारः अस्ति किल तेषां तस्य उच्चारणस्थानं उरः भवति अतः उरः अपि इति अन्यमेकं उच्चारणस्थानम् अस्ति। अनन्तरम् आभ्यन्तरयत्नाः इत्युक्ते प्रयत्नाः एफर्ट् प्रयत्नाः द्विधा भवति आभ्यन्तर बाह्य आभ्यन्तर इत्युक्ते आन्तर internal effort the effort required to pronounce a letter are of two types internal and external. Internal is abhyantara yatnaha, abhyantara prayatnaha, or antara prayatnaha, you can say. External effort, bhagya prayatnaha, bhagya yatnaha. Iti yatna dvayamasti. Effort is classified into two. Abhyantara, antara iti. Ityevam sthanani uktani. वर्णोत्पत्त्यर्थम एतैः स्थानैः प्रायः जिह्वायाः सन्निकर्षः अपेक्षितः। अनन्तरं अयं सन्निकर्षः चतुर्विधा विभक्तः वर्तते। स्पृष्टः, ईषत् स्पृष्टः, विवृतः, ईषत् विवृतः इति।
एते आभ्यन्तर यत्नः इति कथ्यन्ते। अत्र पश्यतु, अयं सन्निकर्षः चतुर्धा विभक्तः वर्तते। स्पृष्टः, ईषत् स्पृष्टः, विवृतः, ईषत् विवृतः इति। वर्ण उत्पत्त्यर्थम् एतैः स्थानैः प्रायः जिह्वायाः सन्निकर्षः। जिह्वायाः सन्निकर्षः इत्युक्ते टङ्ग्। The सन्निकर्षः is what is सन्निकर्षः? परसन्निकर्षः संहिता इति दृष्टमेव किल? What is सन्निकर्षः? Nearer. Nearer. It's near. So what does it mean? जिह्वायाः सन्निकर्षः. What does it mean? जिह्वायाः सन्निकर्षः. Sannikarsha is the close. Jigva is tongue. So the tongue coming to the contact with the sthanam, uchcharana sthanam. Varnotpatyartham, for the sake of the utpatti, production of the varna, the pronunciation of the varna, etegi sthanehi, by this sthana, prayaha, Jihvayaha Sannikarshaha Apekshitaha, the tongue should touch this place of pronunciation for the production of the sound of the letters. That is the meaning. Understand? English translation is the tongue should have contact. That's called Sannikarshaha. The tongue should have contact with the respective place of pronunciation for the respective sound, production of sound. That Sannikarshaha, that proximity of the tongue is of 4 types. Sprishtaha, Ishat Sprishtaha, Vivrtaha, Ishat Vivrtaha. One more also it is there. Samvrtaha, it is not given. We'll see that later. But you understand what I say now? Anji. I'm not sure whether Sanskrit line you would be able to understand. That's why I gave a translation. Translation must be clear, right? See, if the tongue is not there, can you pronounce a letter? No. How the sound comes, you have to understand. The sound comes because of the touch of the tongue, you know, the touch of the tongue. The tongue touches the different places of your mouth, and the hair is expelled. It's like whistling. How do you whistle? Whistle is you expel more air and keep the tongue in a certain position. Whistle comes. So sound also is like that only. So the tongue touches a different place of pronunciation, and that touching, that contact with the Uchcharana Sthanam, that proximity, that closeness, that makes a difference. It doesn't. It can touch, literally touch. It means a close contact, or there may be some gap between the tongue and the Uchcharana Sthanam. That is possible. So like that, different possibilities are there. That is possibilities only is given as 4. Understand? Sharaji. So now you see, atra evam vyavastha abhyantara prayatnah sprishtaha vargiya vyanjananam abhyantara prayatnah bhavati sprishtaha. So sprishtaha atava sparsha, another word for vyanjanam is sparshaha, vyanjanani sparshaha, because sparsha means touch, contact. Eteshu pavargiyanam uchcharane. Pavargya means kavarga, chavarga, tavarga, pavargiyanam. Ityukte all the varga vyanjanani uchcharane oshtayogo sparshaha bhavati. Anyesham uchcharane sthananam jighvayaha cha sparshah bhavati. Sparshah bhavati iti ataha sprishtaha yatnaha. So eteshu pavargiyanam uchcharane oshtayogo sparshah bhavati. There is contact of, it's again just giving an example for pavargiya. Okay. Pa, bha, bha, bha. When you say pa, the oshta has to touch, the lips has to touch, then only you will get a sound. Without touching the lips, can you produce the sound? No. It's just given an example. Pavarga, for the example,
the Pavarga letters, the lips has to touch, then only you can pronounce. Therefore, because the touch is the sparsha, that's why it's called sprishta. Sprishta is sparsha. The word sprishta from sparsha only. Okay, sprishta only. Sparshaha bhavati ityata sprishtaha yatnaha. Because sparsha, the contact is that, therefore the yatna, the effort is sparshaha iti, sprishtaha iti. Anyesham uchcharane sthananam jigvayaha cha sparsha bhavati. In the case of Pavarga letters, there is contact, there is touch of the tongue, the lips. There is touch of the lips, upper lip and lower lip. In the case of Pavarga letters. Whereas for the other letters, the letters belonging to other class, Anyesham varganam, varga vyanjananam uchcharane sthananam Jikhvayaha cha sparsha bhavati. The jikhva, the tongue, touches the respective place of pronunciation. Because it touches, therefore close contact, that is called sparshaha. Because sparshaha is the sparshanam is there, that is why it is called sprishtaha. So that is one type of effort. Understand? Yes? Yes, sir. So, Hanji. in the case of Kavarga, there is sparsha between the tongue and the kanta. In the case of Chavarga letter, there is sparsha between the tongue and the palate. In the case of Tavarga, there is sparsha between the tongue and the teeth. In the case of Tavarga, there is sparsha between the tongue and the roof of the tongue, roof of the mouth. That is why it is. And in the case of Pavarga, we know that the lips touch each other. Pa, iti. So, sparshaha ityatah sprishtaha prayatnah bhavati vargi vyanjananam. Clear? Sprishtaha. Next one. Ishat sprishtaha. Ishat sprishtaha is slight contact. Not as, this is all division. Okay, you have to imagine certain things. Sprishtaha is not that much contact as the previous one. That is ishat. A little, a slight. Yara lava. एतेषाम् उच्चारणे अल्पः ईषत् इत्युक्ते अल्पः इत्यर्थः अल्पः स्पर्शः भवति अतः ईषत् स्पृष्टाः अन्तस्ताः ईषत् स्पृष्टाः भवन्ति इति नोट अन्तस्ताः ईषत् स्पृष्टाः ईषत् is little slight contact so close contact slight contact you can remember like that vargi vyanjana is close contact ईषत् स्पृष्टा अन्तस्था is close contact vivrtaha all swaras are vivrtaha. Vivrtaha. Etesham uchcharane sthananam jikhvayaha cha sparshaha na bhavati ataha ete vivrtaha. Vivrta means open. There is no contact between the tongue and the place of pronunciation. This is what I said. You have to visualize how it is. You cannot do the anatomy and understand. Difficult. All these things are given by the rishis and Karnas. So therefore, you have to visualize certain things. A, I, U, R, L, L. There they say jikhva doesn't contact, but the tongue goes and to the uchcharana sthanam, the tongue touches the uchcharana sthanam. I mean, not touches. The tongue approaches the uchcharana sthanam and there is no contact with the uchcharana sthanam. Then the sounds produced are called, then the effort involved is called. The effort involved in producing the vowels is called vivrtaha. That effort is called vivrta, which is employed for the production of the sounds of the vowels. Where what happens is the tongue approaches the uchcharana sthan, the place of pronunciation, but not having contact. That prayatna is called vivrta. Understand? Then Ishad Vivrtaha. Again, Ishad Vivrtaha. Little opening. Not Virta is complete opening. Ishad Vivrtaha is slight opening. What are they? Shasha Saha Ushma Varnanam Abhyantara Prayatana Bhavati Ishad Vivrtaha Etesham Uchcharane Sthananam Jikhvayaha cha Atyantam samipyam bhavati, close proximity. Close but not touching. If it touches, it becomes sprishtaha.
Sparsha, it becomes Sprishtah athava Sparshaha. Sparsha will come, Vyanjanam will come when you pronounce. So, Atyantam Samipyam Bhavati. So, Jikhvayaha दृष्ट्या एव जिह्वायाः किं जिह्वायाः सामीप्य दृष्ट्या एव एतेषां विभागः भवति ईषत् स्पृष्टः विवृतः ईषत् विवृतः स्पृष्टः इति all based on the tongue only. The tongue has to move, the tongue has to dance inside the mouth for the production of the sound. Alpam vivrtatvam bhavati ityatah ete ishat vivrtaha. Alpam vivrtatvam means little opening, samipyam. Whereas for swaraha there is a wide gap, open. That's what we call open. In some books I have given the translation open, and this is called slight open. So close, one is close, other one is slightly close, other one is open, other one is completely open. So four are there. Completely open is vivrtaha. Little open is ishat vivrtaha. Complete touch is sprishtaha. Slight touch is ishat sprishtaha. And there is one more reason is not given here, but also Vedah asti kevalam iti hrasva akarasya samvrtaha bhavati. Samvrta means contraction. Is contraction. You say how do you say that is here there is some contraction of the uchchana sthana. That is not in the case of the other vowels. I, u, there is no contraction. Okay, therefore akarasya hrasva akarasya tu samvrtaha bhavati prayatnaha. That is atra na dattam, but you remember that. You know, you understand this abhyantara prayatna. Anji. This etat jnanam avashyakam. Kimartam avashyakam sandhi vishaya api anya vishaya api etat jnanasya etat ज्ञानस्य उपयोगं द्रष्टुं शक्यते सन्धि विषये अपि अन्य विषये अपि स्मर्तव्य अंशाः पश्यतु अत्र कः सन्धिः स्मर्तव्य अंशाः सन्धिः अस्ति स्मर्तव्यांशाः अस्ति किल what sandhi is that Savarnadir. so वदतु कथं सवर्णः दीर्घः भवति अत्र स्मर्तव्य Amsha. अत्र अकारः एव प्रथमवर्णः अतः अकारः अकारात् परे अकारः अस्ति सवर्णः भवति अन्तरमेव अनुस्वरः भवति अतः स्मर्तव्यांशाः इति इदानीं स्मर्तव्यांशाः पदम् अर्थबोधकः वर्णसमूहः वर्णानां समूहम् एव पदं भवति अर्थबोधकः भवति वाक्यं पदानां समूहम् एव वाक्यम् इति वर्णः पदस्य अवयवः वर्णः अक्षरं वर्णः मातृकाः समान अर्थकाः अक्षरम् अपि वक्तुं शक्यते अथवा वर्णः क्षरमित्युक्ते न क्षरति तेषां विनाशः न भवति प्रकृतौ अपि अस्ति ध्वनिः अस्ति तेषां विनाशः कदापि न भवति अतः एव अक्षरसमाम्नायम् इति समाम्नायम् इति वेदस्य अन्यनामपि अस्ति समाम्नायम् अक्षरसमाम्नायम् इति मागेश्वर सूत्रस्य अन्यनाम अक्षरसमाम्नायम् वर्णः प्रेर्यते कण्ठादिस्थानेभ्यः प्रेर्यते इति वर्णः मातृकाः अपि अन्यनाम मातृकाः वर्णाः कति भवन्ति 49 त्रिविधाः वर्णाः स्वराः व्यञ्जनानि अयोगभागाः इति स्वरभेदाः ह्रस्वः दीर्घः प्लुतः उदात्तः अनुदात्तः स्वरितः अनुनासिकः अननुनासिकः इति त्रिविधभेदाः सन्ति ए ओ ऐ औ एतेषां ह्रस्वः नास्ति लवर्णस्य दीर्घः नास्ति ऐकारस्य औकारस्य च लुप्तस्य चतस्रः मात्राः
सारी प्लुतस्य न प्लुतस्य क्षम्यताम् ऐकारस्य औकारस्य च प्लुतस्य चतस्रः मात्राः चतस्रमात्राः अधिक द्विकाल मात्रा अधिकं भवति चेत् प्लुतः भवति चतस्रमात्राः इति अत्र दत्तं किमर्थम् अत्र दत्तम् इति न जानामि यदि त्रिमात्रकालेन अथवा अधिककालेन उच्चारणं भवति चेत् तेषामेव प्लुतः इति नाम अस्ति उदात्तः अनुदातः अत्र उदाहरणम् अस्ति व्यञ्जनानि वर्गीयव्यञ्जनानि अवर्गीयव्यञ्जनानि इति द्विविधानि यवलाः इत्युक्ते अन्तस्थः प्रथमत्रयः वर्णाः अन्तस्थे वर्तमानः त्रयः वर्णः प्रथमत्रयः वर्णः याबाल अनुनासिकाः च वर्तन्ते अयोगभागाः अनुस्वारः विसर्गः जिह्वामूलीयः उपध्मानीयः सप्तस्थानानि कंठ तालु मूर्धा दन्तः ओष्ठौ नासिका उरः इति दृष्टमेव इदानीं हकारस्य उच्चारणस्थानं यदि संयुक्तव्यञ्जने हकारस्य उच्चारणस्थानम् उरः भवति चत्वारः आभ्यन्तरप्रयत्नाः स्पृष्टः ईषत्पृष्टः विवृतः ईषद्विवृतः तत्तु पञ्च भवति संवृतमपि अस्ति संवृतः अकारस्य केवलं ह्रस्व अकारस्य संवृतः भवति कॉन्ट्रैक्शन तदत्र नक्तं किन्तु तदपि अत्र योजयितुं शक्यते पञ्च आभ्यन्तरप्रयत्नाः इति अनन्तरं अत्र पश्यतु एकं मुख्य विषयमस्ति ब्रह्म अपराह्न वह्निः इत्यादीनां लेखन अवसरे in the time of writing यद्यपि अकारः प्रथमं लिख्यते ततः मकार नकार नकाराः तथापि उच्चारण अवसरे प्रथमं मकार नकार नकाराः एव उच्चार्यन्ते ततः अकारः understand what is this we know it that is why we say that is why we say brahma brahma not brahma okay brahma I will tell you later brahma not brahma some people say brahma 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 that is wrong brahma even though hakara is first that's what is given यद्यपि अकारः प्रथमं लिख्यते ततः मकारः नकारः अस्ति तथापि उच्चारणावसरे किं कथं भवति प्रथमं मकार नकार तेषाम् उच्चारणं भवति अनन्तरमेव हकारः अतः ब्रह्म अपराह्न वह्निः एतावदेव उच्चारणं कर्तव्यम् इयम् अवस्था यत्र हकारेण मकार नकार नकाराणां संयोगः तत्र दृश्यते this only in the case when hakara along with akara makara nakara comes then only this you will see hakara makara mudra nakara then the nakara only the three letters along with the three letters akara is there then only you see this yam avastha yam vyavastha hakarat na ma varat nasikyam taitriya pratishakyam is a that's also a grammar for the particular branch of the Taittiriya not Upanishad, Taittiriya, that Shaka is there. Pratishakyam, grammar is there. Tatra Dattam. Hakarat, Nam Aparat, Nasikyam. We can note this. If somebody asks, you can tell why it is like that. Because in the Taittiriya, Pratishakyam, it is said, Hakarat, na makarat nasikyam bhavati. Okay. Also, one more thing, that is a sutram, I think, I don't remember the sutram. Brahma aparanna vanni etavadapi vaktam shakyate. Hakarasya sthane makaraha adesham krutva brahma iti. Tadvateva aparanna hakarasya sthane nakarasya adesham krutva aparanna tadvateva vannihi api vaktam shakyate. Understand? Om Sharanji.
Please tell all of you, can you follow Sanskritam? Is it difficult or easy or understandable? Last one, can you explain in English, Sharji? See, Brahma, the word is the right there. According to the Taittiriya Pratishakya, Brahma, taking that word as an example, Makara to be pronounced first and then only Akara. Brahma, it has to be. Okay. Don't pronounce the word as it is in the order of writing. Hakara followed by Makara, it is there in the writing. So, but you should not pronounce that like that. Makara first and then Hakara. Understand? Yes, Sharji. Yes, sir. This is one thing. Second thing is that Hakarasya sthani, in the place of Hakara, the following letter, whatever the Makara, Mudani Nakara, Danti Nakara comes, that can come as an Adesha. So therefore, Brahma, replace Hakara by Makara, what will be there? Brahma. Similarly, Aparana. Similarly, Vanni. It is as though, look, Makara is there twice. That is pronunciation also, it is there. Now you understand Yes, Sharji. what I said? Okay. Idanim, Uttarani, Kripaya, Dadatu, Abhyasaha 2.1. Ekena Vakyena Uttaram Likata. Kopi Vaktam Shakyate. Samskrite Kati Varnaha Prasiddhaha. Ekonasashti. Ekonashashti. No, Nava. Nava Panchashatari. Ekada. Ekona Varnaha Prasiddhaha. Okay, sir. Udatah, Anudatah, Swaitah, Yete. Katam Likyante. Katam Likyante is difficult. You have to show. Okay, Kitu Vaktam Shakyate. Anudatah Katam Likyante. Katam Likyate Anudatah. Daha. Rekha Bhav. Chinna Rekha. Reka, Madhya. Adoba. Lower part. No, Kevalam Katam Likyante. Now, Na. Adobagi. Adaha. Like. Adaha. Rekha. Bhagebhyaha Uchcharyamanaha Swaraha Anudataha Bhavati Tattu Uchcharana Drishtya. Tasmin with Tatatra Prishtam. Atra Katam Likyante Eva Prishtam. Okay. How do you write? That's all. How do you represent a Udata in writing? Rekha Chinna Adaha Rekha Asti. Adaha Swarana Adaha Rekha Asti Chet Tesham Nama Eva Udataha iti. Clear? Vaidikeshu Etavateva Likyante. Vaidikeshu, yes, Vedeshu. Svaritaha? Upari. Rekha. Upari Rekha. Swarasya Upari Rekha Asti. Udataha. Chinnam kopi chinnam asti va? Kopi Chinnam Nasti. Chinnam Nasti. Kimapi chinnam nasti udatasya. Udata swarasya kimapi chinnam nasti. Anantaram. Kesham swaravardanam rasvaha na santi. Oh, continue. Ye, Ye I O Au. A, I, O Au. Sanyukta Swaranam Rasvaha na santi. Sanyukta Swaraha Kati Chatvaraha Bhavanti. Chatvaraha Sham Rasvaha na santi. Kesham Vyanjananam Anunasika Vedaha Vartante. Kesham Vyanjananam. Yarava. Ya va No Repan Asti. Ya va la. Yavalaha. Yavala. Yavala இருந்தானே Yavala. Yavalaha Annasike Vedaha Vartante. Uchcharana sthanani kati vartante kani tani. Uchcharana sthana kati sapta tani kani vadatu. Anta, Talu, Talu Murda Dantaha Hoštau Nasika, and Ura. Puraha bhavati. Atra yojayata abhyasa 2.2. Hakaraha tasya uchcharanasthanam
कण्ठः पकारस्य दन्तः ओष्ठ अत्र उत्तरं दत्तम् अनुस्वारः नासिका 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 अनुस्वारस्य सकारः दन्तः तस्य सूत्रमस्ति शिक्षासूत्रं वदतु लिट्लसानां दन्ताः सम्यक् इकारस्य इकारस्य तालु तालु सूत्रम् इचुयशानां तालु सम्यक् अनन्तरं रिक्तस्थानं पूरयत अनुस्वारः डैश् चिह्नेन निर्दिश्यन्ते डैश् चिह्नेन बिन्दु बिन्दु उपरि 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 स्वरस्य उपरि बिन्दु चिह्नेन निर्दिश्यते अनुस्वारः लिकारस्य डैश् नास्ति दीर्घः दीर्घः नास्ति लिकारस्य दीर्घ अभावः दीर्घः न स्वरवर्णाः डैश् सन्ति कति स्वरः द्वाविंशतिः पदसमूहः तेषां पदसमूहस्य वाक्यं उकारस्य उच्चारणस्थानं ओष्ठौ उकारस्य अनन्तरम् अष्टाध्याय्याः विषयः अत्रैव अष्टाध्यायी विषये चर्चा आरम्भं भवति अत्रैव आरम्भं भवति तस्मिन् विषये अनन्तरम् कक्षायां पश्यामः यदि संशयः अस्ति चेत् प्रष्टुं शक्यते संस्कृतभाषायां कक्षा भवति चेत् कथं भवति ज्ञातुं शक्यते किल यत्किमपि अहं वदामि संस्कृते आङ्ग्लभाषा यामपि प्रयोजनम् उपयोगं करोमि यदि अनुवादम् आवश्यकं चेत् तदपि करोमि यदि कोऽपि क्लिष्टः अस्ति चेत् कृपया वदतु अनुवादं यत्र तत्र here and there. Whenever you want, you ask me Anuvada English translation. I'll tell you. Otherwise, you can do it in Sanskrit. Yeah, avagacchati. You have any difficulty in understanding up to now, second chapter? Yes. See, the knowledge of the letters, the knowledge of the Ucharana Sthanam, the praise of pronunciation, all these things are important. This only gives you a strong base to understand the language. I've seen some people doing, in fact, advanced or even college. They don't know all these basics. Without basics, they speak, they do all those things, but they don't know the basics. Yeah, they speak very good Sanskrit. They speak Samyak. That is a matter of practice, actually. You have to practice. When I ask, you're not opening your mouth. Even in Sanskrit Sambhashanam class, not opening means English only even comes. But no, I'm not saying it will come. We will see. We are having class afternoon by 2 o'clock. So we'll try the simple words first. You have to try. Actually, I was hesitant to use some simple vakya, but since you have difficulty, I think we have to start from simple vakya. You don't think we are starting from simple vakya? We have to start from simple vakya because that Sanskriti, that familiarity be there. Even to say this is a book, how do you say it? I said correctly only. We have to start from here only. Immediately we start with Eshaha. We don't see what gender Pustakam is. Eshaha, then suddenly you remember, oh, Pustakam is neuter gender. Now I have changed Eshaha to Etat. Now what is the Etat? This is Eshaha, Etat Shabda. For Napumsakalam, it's Pratama Vibhakti, Etat, Etani. Then you have to remember Etat and fix it. Etat Pustakam. If something is little difficult, if I give, then that is why I said Abhyasa, the Prayatna. Once you are familiar, you will never say Eshaha Pustakam. Etat Pustakam, you only will say. Even in sleep, midnight, 2 o'clock, I wake you up and ask you, you say Etat Pustakam, you will never say Eshaha Pustakam. That familiarity has to come. That is why that we read the basics. But you should be able to say it by this time now.
Doesn't matter. As I said, it's only come by abhyasa. At least this X class Yes. can be a what do you call a starting factor, starting thing to have Sanskrita Sambhashana. That is why this I'm trying to do in Sanskritam. Okay. Vyakaranam Sanskritam through Sanskritam. That can be done now because you have enough base, sufficient background is there for you. Sambhashanam, that we will improve. I told you, 6 months. Pratigya, 6 months. We will make it happen. The drilling will be there after 2 o'clock. Please come. Om Purnamadah Purnamidam Purnat Purnamadachyate Purnasya Purnamadaya Purnamevavashishyate Om Shanta Shanta Shanti Harihi Om Shri Gurubhyo Namaha Harihi Om Dhanyavadaha. In the beginning of the class, the beginning of the class, did I share my PowerPoint or I was sharing this only? You are sharing this only. Not PowerPoint. Not the PowerPoint, yeah. I was moving the PowerPoint, showing one by one shloka. That's what we do in class. But I didn't realize that I didn't share it. Okay, anyway. But I told suddenly it's not PowerPoint. Okay. Then suddenly I realized when I want to share this and I saw this is already being shared. Okay. Yes. Dhanyavad. Sharanji, Sharanji, Yeah. we are not, a couple of us are not able to attend because it's middle of the night for the spoken Sanskrit. Is there any other way we can just read the book or something like that, or how can we do that? That's why the recording is there. I can add your name in that. You can listen to that and practice. Okay, we'll do that. Thank you. The class is just fun. Okay. That's not serious class also. You can listen. Yeah, I know. I would. That's a really good class. Yeah, that's a really good class. I listened to one. Yeah, afternoon we cannot have a very. But it's in the middle. We cannot have a this class. So it's a relaxed class. Fun will just. Yeah. Okay. Yeah. As the recording is there, I will add your name. Anyway, I have added your name. You gave me your email ID wrong in Yeah. and then I gave you correct ID. I have added already. So this class also you should be able to open and see. Okay. Okay. So every Sunday we'll do the Astadhyayi and then the Thursday the other class. Is that how we're following now? Not Sunday. This is very okay for you. Sunday, yes. For you Sunday, for us it's Monday. Yeah, for us Sunday. Yes, yes, that's like that. Yes. Other class on that is on. Okay, thanks. Thursday or Friday. That we'll do the Churadigana. We'll complete and then after that Karakam or whatever it is, we'll continue that. Okay, so that you have no more. When I do even in that class also this Vyakaranam, then that time I can quote the sutras which you are going to see here. That's what is the introduction to the next chapter is introduction to Ashtadhyaya. So we will have Ashtadhyaya books and I will share that with you also. That we will refer it frequently. Yeah, okay. Dhanyawad. We'll see. Sharanji, one question. Thank you. Yes. When we write Brahma in English, we write B-R-A-H-M-A. I think now we should start writing as B-R-A-M-H-A. That is how we written. Brahma is the translator's problem. So we should not write it as or B-R-A-M-M-A also you can write. Nothing wrong. Right. Either B-R-A M-H-A or B-R-A-M-M-A. B-R-A-H-M-A. That is why even I have seen some sannyasis also while they're teaching even in foreign countries. They say Brahma. What is Brahma? It is wrong. There is no Brahma. Okay. I have heard one Swami is a famous Swami. His pronunciation is Brahma because they don't know Sanskritam they don't have Sanskritam background, and they studied Shastram on their own or through English translation, not in a traditional way. So that is why the tradition is important. Right. That's why the teaching, the tradition, you have to learn the Shastra from the teacher, they say. Why? Because then only you will know all those things. They depend on English translation or some video or some audio, something here and there. That's a problem.
Right. ಧನ್ಯವಾದ sir. ಧನ್ಯವಾದಗಳು. ಧನ್ಯವಾದ. ಧನ್ಯವಾದಗಳು ಶರಣ್ಜಿ. ಧನ್ಯವಾದ. ಧನ್ಯವಾದಗಳು. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ.